गणपतये नमः। नवग्रह प्रार्थना। आरोग्यं पद्मबन्धुः वितरतु नितरां सम्पदं सीतरश्मि। भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिं च सौम्य। सौभाग्यं देवमन्त्री रिपुभयशमनं भार्गवः शौर्यमाङ्किं। दीर्घायुः सिंहिकेयः विपुलतरयशः केतुराचन्द्रतारम्। अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च। शान्तिरस्तु शुभं मेस्तु ग्रहाः कुर्वन्तु मङ्गलम्। इति श्रीनवग्रह अर्पणमस्तु। श्रीनवग्रहदेव की जय। ॐ गणपतये नमः। नवग्रह पीडाहरस्तोत्रम्। ग्रहाणामादिरादित्यो लोकरक्षणकारकः। विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिः सुधागात्रः सुधाशनः। विषमस्थानसम्भूतां पीडां हरतु मे विधुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा। वृष्टिकृत् दृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपो जगतां चन्द्रपुत्रो महाद्युतिः। सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः। अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्राणदश्च महामतिः। प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः। मन्दचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशीरा महावक्त्रो दीर्घद्रंष्ट्रो महाबलः। अतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखि। अनेकरूपवर्णैश्च शतशोऽथ सहस्रशः। उत्पातरूपो जगतां पीडां हरतु मे तमः। श्रीनवग्रह पीडाहरस्तोत्रम् अर्पणमस्तु। नवग्रहदेव की जय। गणपतये नमः। नवग्रह कवचम्। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः। मुखमङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरं च शनिः पातु जीवा मे दितिनन्दनः। पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च। तीर्थयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशो राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहाः शुभप्रदा। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतां रक्षां पठेद्वयस्तु भक्त्या स प्रयतः सुधिः। स चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्या सुरूपा सुमनोहराम्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारयेन्नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्तेवं गुर्वं गणागमः। सर्वपापे प्रमुच्येत कवचस्य च धारणात्। नारी वामभुजे धृत्वा सुखेश्चर्यसमन्विता। काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बह्वपत्या जीवत्वस्सा कवचस्य प्रसादतः। इति ग्रहयामले उत्तरखण्डे नवग्रह कवचम् अर्पणमस्तु। नवग्रहदेव की जय।